अग्रे पश्यामि तेजो निबिडतरकलायवली लोभनीयं पीयूषप्लविदोऽहं तदनु तदुदरे दिव्यकैशोरवेशं तारुण्यारम्भरम्यं परमसुगरसास्वाद रोमाञ्चिताङ्गै आवीतं नारदाद्यै विलसत् उपनिषत् सुन्दरी मण्डलैश्च नीलाभं कुञ्जिताघ्रं खनममलतरं संयतं चारुभङ्ग्या रत्नोत्तंसाभिरामं वलयितम् उदयचन्द्रगैः पिञ्जजालैः मन्दारस्रग्नवीतं तव पृथुकभरीभारम् आलोकयेऽहं स्निग्धश्वेदोर्ध्रपुण्ड्राम् अपि च सुललितां फालबालेन्दुवीथिम् हृद्यं पूर्णानुकम्बार्णवमृदुलहरी चञ्चलभ्रूविलासैः आनीलस्निग्धपक्ष्मावलिपरिलसितं नेत्रयुग्मं विभो ते सान्द्रच्छायं विशालारुण कमलदलाकारम् आमुग्धतारं कारुण्यालोकलीला शिशिरितभुवनं क्षिप्यतां मय्यनाथे उत्तुङ्गोल्लासिनासं हरिमणिमुकुर प्रोल्लसत् गण्डपाळि व्यालोलत्कर्णपाशाञ्जितमकरमणि कुण्डलद्वन्द्वदीप्रम् उन्मीलद्दन्तपङ्क्ति स्फुरत् अरुणतरच्छाय बिम्बाधरान्ध प्रीतिप्रस्यन्ति मन्दस्मितमधुरतरं वक्त्रमुद्भासतां मे बाहुद्वन्द्वेन रत्नोज्ज्वलवलयभृदा शोणपाणिप्रवालेन उपात्तां वेणुनाळे प्रसृतनखमयुङ्गाङ्गुलीसङ्गशारां कृत्वा वक्त्रारविन्दे सुमधुरविकसत् रागम् उद्भाव्यमानैः शब्दब्रह्मामृतैस्त्वं शिशिरितभुवनै सिञ्च मे कर्णवीथिम् उत्सर्पत्कौस्तुभ श्रीतदिभिः अरुणितं कोमलं कण्ठदेशं वक्षश्रीवत्सरम्यं तरलतरसमुद्दीप्रहारप्रतानं नानावर्णप्रसूनावलिकिसलयिनीं वन्यमालां विलोलत् लोलम्बां लम्बमानाम् उरसि तव तथा भावये रत्नमालाम् अङ्गे पञ्चाङ्गरागैः अतिशयविकसत् सौरभकृष्टलोकं लीनानेकत्रिलोकी विततिमपि कृशां बिभ्रतं मध्यवल्ली शक्राश्मन्यस्ततप्तोज्ज्वल कनकनिभं पीतचेलं दधानं ध्यायामो दीप्तरश्मिस्फुट मणिरशना किङ्गिणी मण्डितं त्वाम् ऊरु चारु तवोरु खनमसृणरुचौ चित्तचोरौ रमाया विश्वक्षोभं विशङ्क्य ध्रुवम् अनिशम् उभौ पीतचेलावृताङ्गौ आनम्राणां पुरस्तात् न्यसनधृतसमस्तार्तपाळि समुद्गच्छायं जानुद्वयं च क्रमपृथुलमनोज्ञि च जङ्घे निषेवे
मञ्जीरं मञ्जुनादैरिव पदभजनं श्रेय इत्यालपन्तम् पादाग्रं भ्रान्तिमज्जत् प्रणतजनमनो मन्दरोद्धारकूर्मम् उत्तुङ्गाताम्रराजत् नखरहिमकरज्योत्स्नया च आश्रितानां सन्तापद्वान्दहन्त्रीं ततिमनुकलये मङ्गलाम् अङ्गुलीनाम् योगीन्द्राणां त्वदङ्गेष्वधिगसुमधुरं मुक्तिभाजां निवासो भक्तानां कामवर्षद्युतरुकिसलयं नाथ ते पादमूलं नित्यं चित्तस्थितं मे पवनपुरपते कृष्ण कारुण्यसिन्धो हृत्वा निःशेषतापान् प्रदिशतु परमानन्दसन्दोहलक्ष्मीम् अज्ञात्वा ते महत्त्वं यदिह निगदितं विश्वनाथ क्षमेत स्तोत्रं चैतत्सहस्रोत्तरम् अधिकतरं त्वत्प्रसादाय भूयात् द्वेधा नारायणीयं श्रुतिषु च जनुषा स्तुत्यदा वर्णनेन स्फीतं लीलावतारैः इदमिह कुरुताम् आयुरारोग्यसौख्यम्. श्री गुरुवायूरप्पा शरणम्.